ओम श्री परमात्मने नमः। श्रीमद्भागवते प्रथमस्कंधे षष्ठोऽध्यायः। सूत उवाच एवं निशम्य भगवान् देवर्षे जन्म कर्म च भूयः पप्रच्छतं ब्रह्मन् व्यासः सत्यवती सुतः। व्यास उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्वभिस्तव वर्तमानो वयस्याद्ये ततः किमकरोद् भवान्। स्वायम्भुवकया वृत्त्या वर्धितं ते परं वयः कथं चेदमुदस्राक्षीः काले प्राप्ते कलेवरम्। प्राकल्पविषयामेतां स्मृतिं ते सुरसत्तम न हेष व्यवधात्काल एष सर्वनिराकृतिः। नारद उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टभिर्मम वर्तमानो वयस्याद्ये तत एतदकारशम्। एकात्मजा मे जननी योषिन्मूढा च किङ्करी मय्यात्मजेनन्यगतौ चक्रे स्नेहानुबन्धनम्। सा स्वतन्त्रा न कल्पासीद् योगक्षेमं ममेच्छति ईशस्य हि वशे लोको योषादारुमयी यथा। अहं च तद्ब्रह्मकुले उषीवंस्तदपेक्षया दिग्देशकालाव्युत्पन्नो बालक पञ्चहायनः। एकदा निर्गतां गेहात् दुहन्तीं निशिगां पथि सर्पो दशत्पदा स्पृष्ट कृपणां कालचोदितः। तदा तदहमीशस्य भक्तानां शमभीप्सतः अनुग्रहं मन्यमान प्रातिष्ठं दिशमुत्तराम्। स्फीताञ्जनपदांस्तत्र पुरग्रामव्रजाकरान् खेटखरवटवाटिश्च वनान्युपवनानि च। चित्रधातुविचित्राद्रिनिभभग्नभुजद्रुमान् जलाशयान् शिवजलान्नलिनी सुरसेविताः। चित्रस्वनैपत्ररथैर्विभ्रमद्भ्रमरश्रियः नलवेणुशरस्तम्ब कुशकीचकगौहरम् एक एवातियातोऽहमद्राक्षं विपिनं महत् घोरं प्रतिभयाकारम् व्यालोलोकशिवाजिरम्। परिश्रान्तेन्द्रियात्माहं तृट्परीतो बुभुक्षितः स्नात्वा पीत्वा हृदे नद्या उपस्पृष्टो गतश्रमः।
तस्मिन् निर्मनुजैरण्ये पिप्पलोपस्थ आस्थितः आत्मनात्मानमात्मस्थम् यथा श्रुतमचिन्तयम् ध्यायतश्चरणाम्भोजम् भावनिर्जितचेतसा औत्कण्ठ्याश्रुकलाक्षस्य हृद्यासीन्मेषनैर्हरिः प्रेमातिभरनिर्भिन्न पुलकाङ्गोतिनिर्वृतः आनन्दसंप्लवेलीनो नापश्यमुभयं मुने रूपं भगवतो यत्तन्मनः कान्तं शुचापहम् अपश्यन्न समयसोत्तस्थे वैक्लव्यार्दुर्मना इव दिदृक्षुस्तदहं भूय प्रणिधाय मनो हृदि वीक्षमाणोऽपि नापश्य मवितृप्त इवातुरः एवं यतन्तं विजने मामाहागोचरो गिराम् गम्भीरश्लक्षणया वाचाम् शुचः प्रशमयन्निव हस्तास्मिन् जन्मनि भवान् माम् द्रष्टुमिहार्हति अविपक्वकषायाणाम् दुर्दर्शोऽहम् कुयोगिनाम् सकृद्यद्दर्शितं रूप मे तत्कामायते नघ मत्कामशनकैः साधु सर्वान्मुञ्चति हृच्छयान् सत्सेवया दीर्घयाते जाता मयि दृढा मतिः हित्वा वद्यमिमं लोकं गन्तामज्जनतामसि मतिर्मयि निबध्येयं न विपद्येत कर्हिचित् प्रजासर्गनिरोधोऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्तो पररामतन्महत् भूतं नभो लिङ्गमलिङ्गमीश्वरम् अहं च तस्मै महतां महीयसे शीर्ष्ण्यावनामं विदधेनुकम्पितः नामान्यनन्तस्य हतत् हतत्रपः पठन् गुह्यानि भद्राणि कृतानि च स्मरन् गां पर्यटं स्तुष्टमनागतस्पृहः कालं प्रतीक्षन् विमदो विमत्सरः एवं कृष्णमतेर्ब्रह्मन्नसक्तस्यामलात्मनः कालः प्रादुर्भूत्काले तडित्सौदामनीयथा प्रयुज्यमाने मयितां शुद्धां भागवतीं तनुम् आरब्धकर्म निर्वाणो न्यपतत् पाञ्चभौतिकः कल्पान्त इदमादाय शयानेऽम्भस्युदन्वतः शिशयीशोरनुप्राणम् विविशेऽन्तरहं विभोः
सहस्रयुग पर्यन्ते उत्थायेदं शिश्रुक्षतः मरीचि मिश्रारुषय प्राणेभ्योऽहं च जज्ञिरे अन्तर्बहिश्च लोकांस्त्रीन् पर्येम्यस्कन्दितव्रतः अनुग्रहान् महाविष्णोरविघातगति क्वचित् देवदत्तामिमां वीणां स्वरब्रह्मविभूषिताम् मूर्छयित्वा हरिकथां गायमानश्च राम्यहम् प्रगायतस्ववीर्याणि तीर्थपादः प्रियश्रवाः आहूत इव मे शीघ्रं दर्शनं याति चेतसि एतद्ध्यातुरचिन्तानां मात्रा स्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनम् यमादिभिर्योगपथैः कामलोभहतो मुहुः मुकुन्दसेवया यद्वत्तथात्माध्यानश्याम्यति सर्वं तदिदमाख्यातम् यत्पृष्ठोऽहं त्वया नघो जन्मकर्मरहस्यं मे भवतश्चात्मतोषणम् सूत उवाच एवं सम्भाष्य भगवान्नारदो वासवीसुतम् आमन्त्र्यवीणां रणयन् ययौ यादृच्छिको मुनिः अहो देवर्षि धन्योऽयं यत्कीर्तिं शारं धन्वनः गायन्माद्यनिदं तन्त्र्या रमयन्त्यान्तुरं जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे व्यासनारदसंवादे षष्ठोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये नमः हरये नमः।